ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपातु सुमसङ्काशं काश्यपेयं महाद्युतिं तमोरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः जपा